చోళ ఖడ్గదా మించు కాహిను ఓ అడవియూవే జయాది बहुपराग राजन किम अभवत सेनापति सप्तदश वर्षात अहम राज्यं करोमि सम्यक महाराजन अधुना मम पुत्रः राज्यस्य कार्यं कुर्यात् इति मम इच्छा अस्ति तत्पश्चात संन्यासं स्वीकृत्वा मोक्षं काम्यते मया हां संन्यास कः एष भवतः मनीषा ए राजन एतत् मार्गं सम्यक् अस्ति कोपि मां एतत् मार्गं दर्शयेत् सेनापति आम् अधुना एव राज्यम् उद्घोषणं करोतु कोपि पण्डितः द्वारम् आगच्छेत् सः वेदपुराणेषु च पण्डितः भवेत् आम् महाराज अस्तु तावदेव भवतु सेनापति एतादृश व्यक्तिम् अम्बेशावः महामंत्री चिंता मास्तु अहम राज्य उद्घोषण करोमि सम्यक बहु सम्यक शुण्वन्तु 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 सर्वावधानेन शुण्वन्तु या कोपि पंडिता वेद पुराणानि उत्तमतया जानाति छात्रा शुण्वन्तु शुण्वन्तु आचार्या शुण्वन्तु शुण्वन्तु सत्यसाई राज्यस्य प्रजा शुण्वन्तु कोपि पंडिता वेद पुराणानि उत्तमतया जानाति सा राजदरबारम् उपस्थिता भवेत् अस्माकं महाराज एनं मेलितम् इच्छति यदि कोपि पंडितं जानाति सा दरबारम् आनयतु शृण्वन्तु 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 महामंत्रे अहं राज्ये उद्घोषणम् अकरवाम् सम्यक् बहु सम्यक् गच्छावः इदानि बहु पण्डिताः मेलितवन्तो परं कोऽपि संस्कृते अपि च वेदपुराणेषु च पण्डितः नासीत् एतादृशपण्डितः कुत्र मिलिष्यति सेनापति अहमपि तदेव चिन्तयामि ॐ भूर्भुवः स्वः कोऽपि संस्कृतपद्यं जपति वा आम् आम् देवस्य धीमहि धियो यो नः प्रचोदयात्
ॐ भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। का गच्छत् अहं पश्यामि। सेनापति महामंत्री इव अत्र मम गृहं किम् अभवत्? आवाम इदानी कोपि मंत्रः शृण्वन्तः तद्भवत स्वरं वा? हां मम एव स्वरं। भवान् संस्कृतं तु जानाति वा इति अहं मन्ये। वेदपुराणेषु अपि तव ज्ञानम् अस्ति वा? हां वेदपुराणानाम् उपनिषदं च सम्यक् ज्ञानम् अस्ति। अत्युत्तमम्। अस्माकं महाराजा भवता एव पण्डितात् ज्ञानं प्राप्तुम् इच्छति। ओहोहो पण्डितमहोदय भवान् आवाभ्यं सह राजदरबारम् आगच्छतु, राजानां पाठयतु। आं सज्जः कृपया तिष्ठतु। आगच्छतु, तं सर्वं पाठयिष्यामि। भवान् अवगच्छति वा? आम् वयम् अधुना प्रस्थानं कुर्मः। आगच्छतु। प्रणामः राजन्। प्रणामः। एषः अस्ति अस्माकं राज्यस्य उत्तममः पण्डितः। सः ज्ञानं विषये सर्वं जानाति। प्रणामः राजन्। प्रणामः। पण्डितवर्य भवतः आगमनं बहु सन्तोषजनकम् अस्ति। धन्यः राजन्। अधुना अहम् उत्तमसंस्कृतं ज्ञातुम् इच्छामि। तत वेदपुराणेषु च उत्तमं ज्ञातुं काम्यते मया। साधु राजन्। एतत् सर्वं ज्ञात्वा मोक्षं लभ्यते वा इति अहं मन्ये। आम् एतत् सर्वं मां पाठयिष्यति वा? आम् एतत् सर्वं पाठयन्तु, अहं सम्यक् प्रयत्नं करिष्यामि। एतत् सर्वं ज्ञात्वा कति समयः आवश्यकः? एतत् सर्वं ज्ञातुं न तु अतिसरलः, न्यूनं 3 वर्षाणि आवश्यकम्। भवान् सज्जः वा? महाराज 3 वर्षाणि? आम् सज्जः, अधुना एव आरम्भं करिष्यावः। ओहो अति उत्तमं, तावदेव भवतु। अति उत्तमं राजन्, गणेशवन्दनाय प्रारम्भं भवेत्। मम पश्चात् वदतु राजन्। वक्रतुण्डमहाकाय वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभा सूर्यकोटिसमप्रभा निर्विघ्नं कुरु मे देवा निर्विघ्नं कुरु मे देवा सर्वकार्येषु सर्वदा सर्वकालेषु सर्वदा। अर्थात् अवगच्छति वा? अवगच्छामि। कृपया स्वीकरोतु। इदम् एतत् शृणोतु। शान्ताकारं भुजगशयनं शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं पद्मनाभं सुरेशं कमलनयनं लक्ष्मीकांतं कमलनयनं योगिरुद्यानगम्यं योगिरुद्यानगम्यं वंदे विष्णुं भवभयहरं वंदे विष्णुं भवभयहरं सर्वलोकैकनाथं सर्वलोकैकनाथं। अर्थात् Thank you.
अवगच्छामि। कृपया एतत् स्वीकरोतु। धन्यः राजन्। इदानीं एतत् पठतु। असतो मा सद्गमया तमसो मा ज्योतिर्गमया मृत्योर्मा अमृतंगमया। आहा, अति उत्तमं राजन्। इदानीं एतत् शृणोतु। पूर्णमदः पूर्णमदः पूर्णमिदं पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते पूर्णमेवावशिष्यते। ॐ ॐ शांति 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 शांति। इदानी संस्कृतं तथा वेद पुराणानां अध्ययनं समाप्तं अभवत्। धन्यवादः पंडितवर्य। कल्याणमस्तु। एतत् धनं स्वीकरोतु। धन्यवादः। इदानी अहं गन्तुम् इच्छामि राजन्। अस्तु। कल्याणमस्तु। इदानीं त्रीणि वर्षाणि गतानि, किन्तु एतत् सर्वं ज्ञात्वापि सन्तोषः न अनुभवति। अहं पण्डितवर्येण सह अवश्यं चर्चां करिष्यामि। मन्त्री, पण्डितवर्य आगच्छति वा? आं महाराज, पण्डितवर्य आगच्छतु। नमो नमः। पण्डितवर्य, अयः अहं किञ्चित् चिन्तनं कृतवान्। चिन्तनं? तत् किं राजन्? इदानीं त्रीणि वर्षात् अधिकं गतानि, भवान् मां बहु पाठयितवान्। सम्यक् सम्यक्। किन्तु किन्तु किम्? अद्यपि मया क्रोधात् नियन्त्रणं न लभ्यते। वृद्धकाले वासनायां च न शक्नुं शक्नोमि। नवरसे अपि नियन्त्रणं न लभ्यते। कथम् एतत्? किम् एतत्? मयि कोऽपि भेदः न वर्तते। कोऽपि भेदः? एतेषु त्रिषु अहं परमपि अपारधनं दत्तवान्। तदपि धनम् अहं कस्मैपि कदापि न दत्तः। तद् सत्यं सत्यं सत्यम्। अहे राजन्, भवान् तु भूसम्पत्तिम् अलङ्कारञ्च प्रदत्तवान्, तदपि सत्यं। किन्तु यत्किमपि ज्ञानं मत्सकाशात् अस्ति तत्सर्वं प्रदत्तं, तदपि सत्यम्। असन्तुष्टोऽहम् असन्तुष्टोऽहं बहु असन्तुष्टोऽहं। पण्डितवर्य, तावद्धनं मयि प्रदातुं तत्सर्वं प्रति ददातु चेत् राज्यात् निर्गच्छतु। मम महाराज महाराज महाराज। अय्यो, तत् सर्वधनं तु मम परिवारार्थं व्ययं भवेत्। कथम् अहं तत् सर्वम् अस्य राजस्य महाराजाय प्रतिददामि? हा, वने एकमहर्षि तु अहं जानामि खलु, स एव मम सङ्कटे उपायं सूचितं समर्थः। अहं तेन शीघ्रं मिलिष्यामि। ओ प्रणामः महर्षि। प्रणामः। भवान् तु प्रख्यात् महान् पण्डितः अस्ति। इदानीं केन कारणेन आश्रमे आगतः? मम जीवने सङ्कटः आगच्छत्, कृपया किमपि उपायं सूचयतु। किम् अभवत्? यत्किमपि ज्ञानं मत्सकाशात् अस्ति तत्सर्वं त्रिषु वर्षेषु अस्य राजस्य महाराजाय प्रदत्तवान्।
किन्तु किम किन्तु तस्मिन् अद्यपि कोऽपि भेदः न वर्तते इति सः मन्ये राज्यात् निष्कासितवान् मां सः बहु असन्तुष्टः प्रभु अस्तु हो मम एकं शिष्यं भवतः राजदरबारं नयतु सः महाराजस्य इच्छानुसारं कर्तुं शक्नोति चिन्ता मास्तु सर्वं सम्यक् भविष्यति हे वत्स अत्र आगच्छतु आगच्छामि गुरुदेव प्रणाम गुरुदेव पण्डितवर्येण सह राजदरबारं गच्छतु तस्मै राजा क्रुद्ध तस्मै निवारणं करोतु पण्डितवर्य हे महर्षि तु समस्या विषये न उक्तवान् स कथं कर्तुं शक्नोति स कथं करिष्यति चिन्ता मास्तु यतहम् अवदत् तथैव करोतु मम गमनस्य आवश्यकता नास्ति तत्र हे त्वं वेदपुराणानां शास्त्राणां विषये जानासि वा किञ्चित् त्वं प्रश्नं मा पृच्छ तेन सह प्रश्ननं करोतु सः एव भवतः प्रश्नस्य निवारणं करिष्यति यदि अवश्यं भवेत् तर्हि तस्य मनसि प्रकटिष्यामि तस्मै अहं ज्ञानं प्रदत्तं प्रणाम गुरुदेव कल्याणमस्तु मंत्री राज्ये सर्वं कुशलं वा आम महाराज एतत् पश्यतु नमो नमः हाँ पंडितवर्य भवान् अत्र केन कारणेन आगतवान् एषः का अहे राजन् महामुने शिष्य एव भवता समस्या निवारणं करोति एषः प्रणामः राजन् प्रणामः एषः पण्डितः किं वदति सः सत्यमेव वदति भवता समस्यायाः समाधानं मम समीपे अस्ति चिन्ता मास्तु माम् अधिकसमयं न आवश्यकः किन्तु राजन् ए किन्तु किम् एक सूचना अस्ति यतहं वदामि तथैव करोतु हाँ अस्तु तदैव करोमि किन्तु एतत् सर्वं ज्ञात्वा मोक्षं लभते वा का भवतः सूचना भवान् मां केवलम् एकदिनाय राजा नियुज्य सिंहासने उपेक्षतु सत्यमेव वदामि तत्पश्चात् मम आज्ञस्य अवश्य पालनं करोतु तत् सर्वं कृत्वा मया क्रोधात् वासनायां च सन्मननं प्राप्नोमि तर्हि तदैव भवेत् महामंत्री तदैव भवेत् आम राजा स्वागतं महामंत्री तत्सर्वं व्यवस्थितं वा आम पंडिता आगच्छतु शीघ्रम आगच्छतु प्रणामः राजन् प्रणामः आगच्छतु कृपया सिंहासनं स्वीकरोतु अस्तु हे सेनापति प्रथमतया येन पंडिता तत्र नयतु
अत्र आगच्छत् पंडिता। एतत् सर्वं किं भवति, किं कृतवान्? तस्य अस्तु रज्ज्वा बद्धतु। अस्तु रज्ज्वा बद्धतु, किं किं? सपि बंधनात् मुक्तिं प्राप्नुं न शक्यात्। सम्यक् कृता बद्धतु सेनापति। अस्तु सम्यक्। इदानीं राजानं तत्र नयतु। तस्य अस्तोपि रज्ज्वा बद्धतु। किं वदसि? सत्यमेव वदामि, अधुना अहमेव राजा, मां विस्मरतो। क्षम्यताम्। आग्नेश्य पालनं भवेत्। अवधानेन बद्धतु सेनापति। सपि बंधनात् मुक्तिं प्राप्नुं न शक्यात्। अस्तो उत्तमम्। हे पंडिता, इदानीं तं राजान् बन् पाशात् मुक्तं कुरु। किं वदसि? आम् पाशा बद्धात्। प्रयत्नं कुरु। प्रयत्नं तत्सर्वम् अशक्यम्। अहं पुनः प्रयत्नं करोमि। तत्सर्वम् अशक्यम्, असमर्थः। भो राजन्, इदानीं त्वं पण्डितबन्पाशात् मुक्तं कुरु। मम अस्तौ तु बद्धौ। त्वमपि प्रयत्नं कुरु। असमर्थः, अशक्यम्। एषे भवतः दोषः। दोषः? यः स्वयं संसारबन्धात् मुक्ता नास्ति, स कथं मोक्षमार्गं दर्शयितुं शक्नोति? भो राजन्, भवान् योग्यव्यक्ते अन्वेषणं करोतु। योग्यव्यक्ते? कीदृशव्यक्ति? यः स्वयं संसारबन्धात् मुक्ता प्राप्नुयात्, सः एव भवतः संसारबन्धनं त्यक्तुं सहायं कर्तुं समर्थः। यः स्वयं मोक्षमार्गं दर्शयितुं समर्थः। एतादृशपण्डितः न सहकरः। किमर्थं? यत्ते संसारमया निबद्धत् क्रोधस्य वासनाय नवरसाञ्च बन्धनेभ्यः मुक्ता नास्ति। तेषां कुत अन्ये धार्मिकज्ञानः? आध्यात्मिकज्ञानं? आध्यात्मिकज्ञानं विना कुत मोक्ष? भो राजन्, अवगच्छति वा? आम् अवगच्छामि। वयं सर्वे प्रथमतया गुरुदेव प्रति गमिष्यामि। शीघ्रं गमिष्यावः। साधु साधु साधु। एषा कथा सद्गुरोः महत्त्वं कथयति। सः निर्मुक्तः, नित्यमुक्तः अस्ति। वयं सर्वे सद्गुरुमार्गं स्वीकृत्य मोक्षं प्रदामि। प्रवाचकः तु वेदपुराणानां व्याख्यार्थं जानाति, न तु अन्तरार्थं। अतः ते मोक्षमार्गं दर्शयति न शक्नोति। अतः सद्गुरुमार्गे स्वीकृत्य संसारबन्धात् मुक्ति प्राप्नुयाम। गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्म गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। गुरुर्विष्णु गुरुर्देवो महेश्वरः
तस्मै श्री गुरवे नमः। That's it. I hope all of you have enjoyed. Now I Jai Jai Bolo Sadhguru Sri Madhusudan Sai Jai Ke Jai.